अक्षातली ओम भूर्भुवः श्री गणपत्यादि पंचदेवताः इहागच्छत। जल लिअ एतानि पाद्यादि एतानि वाद्यादीनि ईश्वरः ओम श्री गणपत्यादि पंचदेवता भ्यो नमः। चानल्य इदमनुलेपनम इदमनुलेपनम ओम श्री गणपत्यादि पंचदेवता भ्यो नमः। अक्षतलिय इदमक्षतम ओम श्री गणपत्यादि पंचदेवता भ्यो नमः। इदं पुष्पम ओम श्री गणपत्यादि पंचदेवता भ्यो नमः। बिल्वपत्र लिए इदं बिल्वपत्रम ओम श्री गणपत्यादि पंचदेवता भ्यो नमः। जल्य एतानि गंध पुष्प उपदीप तांबूल तथा भाग नानाविध नैवेद्यानि ओम श्री गणपत्यादि पंचदेवता भ्यो नमः। पुनः जल्य इदम् आचमनीयम् ओम श्री गणपत्यादि पंचदेवता भ्यो नमः। तुल्य ॐ विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्धिताय नारायणाय श्रुतियज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। कयो ए सब पुष्पांजलि ओम श्री गणपत्यादि पंचदेवताभ्यो नमः। दिल्य कयो ओम भूर्भुवस्वः भगवान श्री विष्णु यहाँ गच्छ। शल्य एतानि पाद्यादीनि ए स्वर्ग ओम भगवते श्री विष्णवे नमः। चानल्य इदमनुलेपनम ओम भगवते श्री विष्णवे नमः। ज्योतिन एते जवतिलाः ओम भगवते श्री विष्णवे नमः। इदं पुष्पम ओम भगवते श्री विष्णवे नमः। बिल्पत्र देवता इदं बिल्वपत्रम ओम भगवते श्री विष्णवे नमः। एकटा तुलसी पात में चानन लगा के दियो। इदम सचंदन तुलसी पत्रम ओम भगवते श्री विष्णवे नमः। देवदेवता इदं दुर्वादनम ओम भगवते श्री विष्णवे नमः। जल्य एतानि गंधपुष्प धूपदीप तांबूल तथा भाग नानाविध नैवेद्यानि ओम भगवते श्री विष्णवे नमः। पुनः जल्य इदम् आचमनीयम् ओम भगवते श्री विष्णवे नमः। फूल दियो। ॐ शान्ताकारं भुजगशयनः पद्मनाभं सुरेशः विश्वाधारं गगनसदृशः मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनः योगिभिर्ध्यानगम्यः वन्दे कृष्णं भवभयहरं सर्वलोकैकनाथं ओम भगवते श्री विष्णवे नमः। फूल अक्षत लिए हाथ में। आं भर्गवः दिवे दिवे देवानां भद्रा सोमतिर्जो यथा देवानां गुमरातिरभिनो निवर्ततां मा देवानां सख्यामुपासे देवा आदिते पञ्चजना शान्तिः पृथिवी शान्तिरापः शान्तिरोगधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधे अभयं कुरु शरणः गुरुप्रजाभ्यो भयं वसूयः विश्वानि देव सवितर्दुरितानि वरासुवान् आसुवा हरिः ॐ सुमुखस्यैकदन्तस्य कपिलो गजकर्णकः लम्बोदरस्य विगतो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं देवः शशिवर्णं चतुर्भुजः प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभिषेकार्थसिद्ध्यर्थः पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। शरणागतदीनार्त परित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलः येषां हृदयस्थो भगवान् मङ्गलाय तनो हरि। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्या बलं देव बलं तदेव लक्ष्मीपते स्मरामि। ॐ लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषां इन्दीवरश्यामो हृदयस्थो जनार्दनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। अनन्या चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमो वहाम्यहम्। सुकृते सकलकल्याणं भाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरिं। सर्वेष्वारम्भकार्येषु त्र्यस्त्रे भुवनेश्वराः देवादि सन्तु नः सिद्धे ब्रह्मेशान जनार्दनः। विश्वेशं माधवं कुण्डं दण्डपाणिं च भैरवं वन्दे काशी गुहं गङ्गां भवानीं मणिकर्णिकां। वक्रतुण्ड महाकाय कोटि सूर्यसमप्रभा निर्विघ्नं कुरु मे देवा सर्वकार्येषु सर्वदा। ॐ श्रीमन्महागणाधिपतये। गणपतिपतये नमः। ॐ लक्ष्मीनारायणाभ्यां नमः। ॐ उमामहेश्वराभ्यां नमः। ॐ सती पुरन्दराभ्यां नमः। ॐ मातृ पितृ चरणकमलेभ्यो नमः। ॐ इष्टदेवताभ्यो नमः। ॐ कुलदेवताभ्यो नमः। ॐ ग्रामदेवताभ्यो नमः। ॐ स्थानदेवताभ्यो नमः। ॐ वासुदेवताभ्यो नमः। ॐ सर्वेभ्यो देवेभ्यो नमः। ॐ सर्वेभ्यो ब्राह्मणेभ्यो नमः। ॐ एतैकं प्रधानदेवताभ्यो नमः। ॐ परमहंस गोस्वामी लक्ष्मीनाथाय नमः। ॐ साङ्ग सायुध सवाहन सपरिवाराय भगवते श्री सत्यनारायणाय नमः। ॐ शान्तिः शान्तिः सुशान्तिर्भवतु, सर्वारिष्ट शान्तिर्भवतु, अयमारम्भः शुभाय भवतु। हा, एक शक्कर है ये। ए, बोल लल्ला। लल्ला बैस जाइए तो, लल्ला बैस जो तो। बुआ कुर्सी पर आबै सुतता। ओम अस्यां रात्रौ वैशाखे मासे शुक्ले पक्षे शुभ पुण्य नवम्यां तिथौ वत्स गोत्रस्य मम श्री अपन नाम शर्मणः सपरिवारस्य सकल दूरितोप सर्गा पक्षान्ते पूर्वक सकल मनोरथ सिद्ध्यर्थम यथाशक्ति गंध पुष्प धूप दीप तांबूल यज्ञोपवीत वस्त्रापुंग नैवेद्यादि अंग देवता पूजा पूर्वक। चतुः प्रहरेषु श्री सत्यनारायण पूजन तत्कथा श्रवणं चाहं करिष्ये। अच्छा जी। ॐ जाग्रत दूरमुदयति दैवं तदु सप्तस्य तथैव वैति दूरङ्गमं ज्योतिघं ज्योतिरेकं धनमिन्मणः शिवसङ्कल्पमस्तु। सङ्कल्पितार्थं सिद्धयः सन्तु, पूर्णा सन्तु मनोरथा, शत्रूणां बुद्धिनाशस्तु, मित्राणां मुदयस्तव। भूमि स्पर्श, हाँ, एक यहाँ था। ॐ भुवनस्य भूमिरस्यादितिरस्य विश्वधाया विश्वस्य भुवनस्य धर्तृ पृथिवीं च पृथिवीन्द्रे महापृथिवीमाहे पुंसेः। जल दियो घंटा उससे। ॐ मानस केतनये मान आयुमान गौमान अस्मे कुडीरिकः मानव वीरानुद्रभाविनौ वधीरहस्मन्तः सदमित्वा हवामहे। हाथ धो लियो। एहिमे एकटा केरा मिठाइ नहि दऽ देबै चूड़ामे? ॐ धान्यवसि धेनु हि देवान प्राणाय तो दानाय तो अव्यानाय तो दीर्घामनु गुणसी नेमाय खे धान देव सविता हिरण्यवाने प्रतिगिरणातोच्छिदेन पान्नाजस्य धामहीनां पयोषि। कलश को छू दियो। ॐ आजिर कलशं मह्या त्वाभिसन्तु इन्दवा पुनरूर्जा निवर्त सोतानः सहस्रं धुक्षोरुधारा पैस्पति पुनर्माभिस्ताद्रे। ॐ वरुणस्य स्तम्भनवसे वर्णस्य श्रियं सर्जने सवर्णस्य हरिसदन यदि वर्णस्य हरिसदनमस्य वर्णस्य हरिसदनमासीद। आबै छी तोहन आँय? ॐ जाः फल निर्जा फला पुष्पा जा सबुष्मिने बृहस्पति प्रसोस्तासानो मंचत्वगुं हसः प्राणाय स्वाहा। अपानाय स्वाहा व्यानाय स्वाहा हिरण्यगर्भ समवर्तताग्ने भूतस्य जातः पतिरेक आसीत सदाधार पृथिवीं व्यामुदे मां तस्मै देवाय हविखा विधेम। ॐ काण्डात् काण्डात् प्ररोहन्त्रे परुखः परुखस्परे एवानो दूर्वे व्रतनु सहस्रेण सतेन च। ॐ अम्बे अम्बिके अम्बालिके नमानियति कसन सौसस्य सुगः सुवद्रिकां कां नीलवासने। ॐ श्री सते लक्ष्मी सपत्न्या महोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिन् व्यातं मा स्नानिघाण मयि घान सर्वलोकं मयि घान। अक्षत लिअ। ओम भूर्भुवः श्री शांति कलशाधिष्ठित गणेशादि देवताः इह गच्छत इह तिष्ठत। जल लिअ। एतानि अर्घ्य लिअ। एतानि पाद्यादीनि ए स्वर्गः। ओम श्री शांति कलशाधिष्ठित गणेशादि देवताभ्यो नमः। चंदन दियो। इदमनुलेपनम् ओम श्री शांति कलशाधिष्ठित गणेशादि देवताभ्यो नमः। ओहिपर हाथ जोड़। अच्छा, इदमक्षतम् ओम श्री शांति कलशाधिष्ठित गणेशादि देवताभ्यो नमः। फूल। इदं पुष्पम् ओम श्री शांति कलशाधिष्ठित गणेशादि देवताभ्यो नमः। इदम बिल्वपत्रम् ओम श्री शांति कलशाधिष्ठित गणेशादि देवताभ्यो नमः। इदं दुर्बादलम् ओम श्री शांति कलशाधिष्ठित गणेशादि देवताभ्यो नमः। जल लिअ। एतानि गंध पुष्प धूप दीप तांबूल तथा भाग नानाविध नैवेद्यानि ओम श्री शांति कलशाधिष्ठित गणेशादि देवताभ्यो नमः। पुनः जल लिया। इदम आचमनीयम ओम श्री शांति कलशाधिष्ठित गणेशादि देवताभ्यो नमः। फूल दियो। गजाननं भूतगणादिसेवितं कपित्थजम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारकं बाबू के एखन का तुलसी पत्ता सब पर दही। गणेश्वर पाद एहि पर सुधा भगवान के कन्या एक एहि प्रसाद। ओम श्री शांति कलशाधिष्ठित गणेशादि देवताभ्यो नमः। अक्षत लिअ। साइडे मन रहता ओ। ओम भूर्भुवः श्री लक्ष्मी इहागच्छ इह तिष्ठ। जल लिअ। एतानि पाद्यादीनि ए स्वर्गः ओम श्री लक्ष्म्यै नमः जानन लिअ। इदमनुलेपनम ओम श्री लक्ष्म्यै नमः। दूसरा प्रसाद के छापि देबै। अपने इदम सिन्दूराभरणम कए देती तऽ ओम श्री लक्ष्म्यै नमः। अक्षत लिअ। इदम अक्षतम ओम श्री लक्ष्म्यै नमः। फूल लिअ। इदम पुष्पम ओम इदम पुष्पम ओम श्री लक्ष्म्यै नमः। बेलपत्र दियौ एकटा। इदम बिलोपत्रम ओम श्री लक्ष्म्यै नमः। जल लिअ। एतानि गन्धपुष्प धूपदीप ताम्बूल तथा भाग नानाविध नैवेद्यानि ओम श्री लक्ष्म्यै नमः। पुनः जल लिअ। इदम आचमनीयम ओम श्री लक्ष्म्यै नमः। फूल दियौ लड़का बाबा। ॐ यासाः पद्मासनस्थाः विपुलकटितटे पद्मपत्रायताक्षिः गम्भीराः वर्तनाभे स्तनभरणमिताः शुभ्रवस्त्रोत्तरेयाः या लक्ष्मीर्दिव्यरूपैर्मणिगणखचिते स्नापिता हेमकुम्भे सा नित्यः पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता। कहियो हे सब पुष्पांजलि ओम श्री लक्ष्म्यै नमः। अक्षत लिया कहियो ओम भूर्भुवः श्री सरस्वती इहागच्छ इह तिष्ठ। साइड में जल लिया। एतानि पाद्यादीनि ए स्वर्गः ओम श्री सरस्वत्यै नमः। चानन लिया। इदमनुलेपनम ओम श्री सरस्वत्यै नमः। इदम सिन्दूराभरणम ओम श्री सरस्वत्यै नमः। अक्षत लिया। इदम अक्षतम ओम श्री सरस्वत्यै नमः। फूल लिया। इदम पुष्पम ओम श्री सरस्वत्यै नमः। बेलपत्र एकटा। इदम बिलोपत्रम ओम श्री सरस्वत्यै नमः। जल लिया। एतानि गंध पुष्प धूपदीप ताम्बूल तथा भाग नानाविध नैवेद्यानि ओम श्री सरस्वत्यै नमः। पुनः जल लिया। इदम आचमनीय ओम श्री सरस्वत्यै नमः। फूल लिया। ओम शुक्लां ब्रह्म विचार सार परमाद्यां जगद व्यापिनी वीणा पुस्तकधारिणीम् अभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। कहियो ये सब पुष्पांजलि ओम श्री सरस्वत्यै नमः। अक्षत लिया। कहियो ओम भूर्भुवः श्री आदि पुरुष इहागच्छ। जल लिया। एतानि पाद्यादीनि ए स्वर्गः ओम श्री आदि पुरुषाय नमः। चानन लिया। इदमनुलेपनम ओम श्री आदि पुरुषाय नमः। अक्षत लिया। इदम अक्षतम ओम श्री आदि पुरुषाय नमः। फूल दियो। इदम पुष्पम ओम श्री आदि पुरुषाय नमः। बिलपत्र। इदम बिल्वपत्रम ओम श्री आदि पुरुषाय नमः। जल लियो। एतानि गंध पुष्प धूपदीप तांबूल तथा भाग नानाविध नैवेद्यानि ओम श्री आदि पुरुषाय नमः। पुनः जल लिय। इदम आचमनीय ओम श्री आदि पुरुषाय नमः। फूल लिय। एष पुष्पांजलि ओम श्री आदि पुरुषाय नमः। अक्षत लिय। कहियो ओम। भूर्भुवः श्री अनादि पुरुष इहा गच्छा इह तिष्ठ जल लिअ। एतानि पाद्यादीनि ए स्वर्गः ओम श्री अनादि पुरुषाय नमः। चानल्य इदमनुलेपनम् ओम श्री अनादि पुरुषाय नमः। अक्षत लिअ इदम अक्षतम ओम श्री अनादि पुरुषाय नमः। फूल लिअ इदम पुष्पम ओम श्री अनादि पुरुषाय नमः। बेलपत्र एकटा इदम बेलपत्रम ओम श्री अनादि पुरुषाय नमः। दुई इदम दुर्वादनम ओम श्री अनादि पुरुषाय नमः। जल लिअ एतानि गंध पुष्प धूप दीप तांबूल यथा भाग नानाविध नैवेद्यानि ओम श्री अनादि पुरुषाय नमः। पुनः जल्य इदम आचमनीयम ओम श्री अनादि पुरुषाय नमः। फूल्य एष पुष्पांजलि ओम श्री अनादि पुरुषाय नमः। अक्षत्रिय गय ओम भूर्भुवः श्री इंद्रादि दशदिक्पालाः यहा गच्छत। एतानि पाद्यादीनि ए स्वर्गः ओम श्री इंद्रादि दशदिक्पाले यो नमः। चानल्य इदमनुलेपनम ओम श्री इंद्रादि दशदिक्पाले यो नमः। अक्षत्रिय इदमक्षतम ओम श्री इंद्रादि दशदिक्पाले यो नमः। फूल्य इदं पुष्पम ओम श्री इंद्रादि दशदिक्पाले यो नमः। इदं बिल्वपत्रम ओम श्री इंद्रादि दशदिक्पाले यो नमः। द्विव इदं दुर्वादनम ओम श्री इंद्रादि दशदिक्पाले यो नमः। इदं दुर्वादनम ओम श्री इंद्रादि दशदिक्पाले यो नमः। जल्य एतानि गन्धपुष्प धूपदीप ताम्बूल तथा भाग नानाविध नैवेद्यानि ओम श्री इंद्रादि दशदिक्पाले यो नमः। पुनः जल्य इदम आचमनीयम ओम श्री इंद्रादि दशदिक्पाले यो नमः। मूल्य एष पुष्पांजलि ओम श्री इंद्रादि दशदिक्पाले यो नमः। अक्षत्रिय ओम भूर्भुवः श्री विनायकादि पंचक सहित नवग्रहाः इहा गच्छत इह तिष्ठत। सर्वलिय जल्य एतानि पाद्यादीनि ए स्वर्गः ओम श्री विनायकादि पंचक सहित नवग्रहे यो नमः। चानल्य इदमनुलेपनम् ओम श्री विनायकादि पंचक सहित नवग्रहे यो नमः। अक्षत्य इदमक्षतम ओम श्री विनायकादि पंचक सहित नवग्रहे यो नमः। मूल्य इदं पुष्पम ओम श्री विनायकादि पंचक सहित नवग्रहे यो नमः। बिल्वपत्र इदं बिल्वपत्रम ओम श्री विनायकादि पंचक सहित नवग्रहे यो नमः। इदं दुर्वादलम ओम श्री विनायकादि पंचक सहित नवग्रहे यो नमः। तुलसी इदं तुलसी पत्रम ओम श्री विनायकादि पंचक सहित नवग्रहे यो नमः। जल्य एतानि गंध पुष्प धूप दीप तांबूल तथा भाग नानाविध नैवेद्यानि ओम श्री विनायकादि पंचक सहित नवग्रहे यो नमः। पुनः जल्य इदम् आचमनीयम् ओम श्री विनायकादि पंचक सहित नवग्रहे यो नमः। फूल्य ओम सूर्यः सूर्यमथेन्दुरुच्चपदवि सनमङ्गलं मङ्गलं। सदा बोधिं च बुधौ गुरुश्च गुरुतां शुक्रं सुखं संसने राहुर्बाहुबलं करोतु सततं केतुं कुलस्योन्नतिः नित्यं प्रीतिकरा भवन्तु मम ते सर्वे नुकूलाग्रहा सर्वे नुवरदाग्रहा। कयो ये सब सपांजलि ओम श्री विनायकादि पंचक सहित नवग्रहेभ्यो नमः। तिल लिअ, कहियो ओम भूर्भुवः श्री ससीत राम लक्ष्मणौ इहा गच्छताम इह तिष्ठताम। जल लिअ, एतानि पाद्यादीनि ए स्वर्गः ओम श्री ससीत राम लक्ष्मणाभ्यां नमः। चानन लिअ, इदमनुलेपनम ओम श्री ससीत राम लक्ष्मणाभ्यां नमः। चोरी की क्या? जौ तिल लिअ, एते जब तिलाः ओम श्री ससीत राम लक्ष्मणाभ्यां नमः। फूल लिअ, इदं पुष्पम ओम श्री ससीत राम लक्ष्मणाभ्यां नमः। बिल्पत्र, इदं बिल्वपत्रम ओम श्री ससीत राम लक्ष्मणाभ्यां नमः। हाँ? एतानि सौचंदन तुलसी पत्राणि ओम श्री ससीत राम लक्ष्मणाभ्यां नमः। एतानि दुर्वादलानि ओम श्री ससीत राम लक्ष्मणाभ्यां नमः। जल लिअ, एतानि गंध पुष्प धूपदीप तांबूल तथा भाग नानाविध नैवेद्यानि ओम श्री ससीत राम लक्ष्मणाभ्यां नमः। पुनः जल लिअ, इदम् आचमनीयम् ओम श्री ससीत राम लक्ष्मणाभ्यां नमः। फूल लिअ, ॐ नीलाम्बुजस्य मलकोमलाङ्गं श्वेता समारोपित वाम भागं पाणौ महासायक चारुचापं नमामि रामं रघुवंशनाथ। एष पुष्पांजलि ओम श्री ससीत राम लक्ष्मणाभ्यां नमः। तिल लिअ, ओम भूर्भुवस्वः भगवान श्री सत्यनारायण इहागच्छ इह तिष्ठ। हाँ, दियौ। फूल लिअ, ओम ध्यायेत सत्यं गुणातीतं गुणत्रय समन्वितं लोकनाथं त्रिलोकेशं पीतांबर धरं हरिं इन्दीवर तनश्यामं शंख चक्र गदाधरं नारायणं चतुर्बाहुं श्रीवत्स पदभूषितं गोविन्दं गोकुलानन्दं जगतः पितरं गुरुं इदं ध्यान पुष्पम ओम सांग सायुध सौवाहन सौपरिवाराय भगवते श्री सत्यनारायणाय नमः। शंख में जल दियो। शंख दियौ तो उम्हर से बेटा। शंख लाबू। हाँ? शंख, शंख। हाँ? मारि खेबी बेटा, उठली ओतऽ से तऽ बहुत भऽ गेल नाटक। आब उठबो तऽ हम पीछा लागबो तोरा। लाडो के सबसे बेसी लाडो के मारबे आब हम। कहैती सब बैस। कहै छियै ओ नाम लै छै ओकर। हाँ, कतौ बैस, चादरे पे जाके बैस, लेकिन बैस। जाहि तू जब तो न जाहि न। अच्छा, एते ओम सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपादः शतकोऽमिगुं सर्वं शृण्वन्त्यतिशतसाङ्गुलं पुरुषे वेदगुं सर्वं यद्भूतं च भाव्यं उदामृतवशेषानजन्येनातिरोहति बाणस्य महिमातो ध्यायास्य पुरुषः पादोस्य विश्वाभूतान् त्रिपादस्यामृतं पुरुषः पादोस्येह पुनः ततो विखङ्गग्राम शासनानसने अभिगतो विराट जायत विराजौ अधिपूरुकः सजातो अत्यरिचन्द्रपश्चात् भूमिमथो पुनः स्माजज्ञा सर्वभूतः संवृतं गृहदाज्यमापसु सकले वायव्यानारण्याग्राम्या सहे तस्मात् जज्ञा सर्वभूतरिचः सामान्य जगिरे छन्दांसु जगिरे तस्मात् तस्मात् जायता तस्मात् स्वा अजायन्त ये केचो भयादतः गाभोः जगिरे तस्मात् तस्मात् जाता अजावयः तां जज्ञं वरहिरुक्षं पुरुषं जातमरतः तेन देवा अयजन्त साध्यायि भये सजयत् पुरुषं व्यरतोः गन्धाभिकल्पयन्नामुखं किमस्य शीर्गे बाहु किमोरुपादौ चेति ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरुतदशेन वैश्यः परिभागुं शूद्रौ अजायत चन्द्रमा मनसो जातसक्षौः सूर्यौ अजायत श्रोत्राद्वायुष प्राणश मुखादग्निरजायत नाभ्यासीदन्तरिक्षगुं शीर्ष्णौ द्योः समवर्तत परिधां भूमिर्सह श्रोत्रादधा लोकां कल्पयन्नायतुपुरुषेण हविघा देवाजग्यमतन्वतावसन्तौ स्यासेदाज्यं ग्रीष्मैर्मः स्वरथभिः सप्तास्यासन् परिधश्रीः सप्तसमितः कृताः देवा यद्यजं धनवाना अवदन् पुरुषं वसुं मा जज्ञेन जज्ञमयजन्त देवास्थानि धर्माणि प्रथमान्यासन्ना ते हनाकं महिमानः सतं यत्र पूर्वे साध्याः सन्ति देवाः। ॐ व्यक्ताव्यक्तस्वरूपाय हृदयपतये नमः। मया निवेदितो भक्त्या अर्घोऽयं प्रतिगृह्यतां एतानि पाद्यार्घा च मणीय अस्नानीय पुनराच मन्यानि। ॐ भगवते श्री सत्यनारायणाय नमः। ओम इमे यज्ञोपवीते बृहस्पतिर दैवते ओम भगवते श्री सत्यनारायणाय नमः। एकटा वीडियो बनै छौ। जल्दी कहियो इदम आचमनीयम ओम भगवते श्री सत्यनारायणाय नमः। वस्त्र लिअ। वैसे एकटा काम ठीक होता। जल इदम वस्त्रम बृहस्पतिर दैवतम ओम भगवते श्री सत्यनारायणाय नमः। आराम से। दोनों हाथ से दे, दोनों हाथ से। सरिया। पाछाँ बेसी छै। जल दियो बेटा। इदम आचमनीयम ओम भगवते श्री सत्यनारायणाय नमः। फूल में चानन लगा के लियो, कहियो ओम श्रीखंड चंदनं दिव्यं गंधाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ प्रीत्यर्थं प्रति गृह्यताम् इदमनुलेपनम् ओम भगवते श्री सत्यनारायणाय नमः। ज्योतिर्लिय एते जमतिराः ओम भगवते श्री सत्यनारायणाय नमः। पिरका वाला फूल लियो, कहियो ओम नमस्ते विश्व रूपाय शंख चक्र धराय च पद्मनाभाय देवाय हृषिक पतये नमः। नमो अनंत स्वरूपाय त्रिगुणात्म विभाजने इदं पुष्पम ओम भगवते श्री सत्यनारायणाय नमः। एकटा फूल के माला ल लिअ, कहियो इदम पुष्पमाल्यम ओम भगवते श्री सत्यनारायणाय नमः। दू तीन टा तुलसी पात में चानन लगाबू, कहियो एतानि सचंदन तुलसी पत्राणि ओम भगवते श्री सत्यनारायणाय नमः। दू तीन टा दुइब लिअ, कहियो एतानि दुर्वादलानि ओम भगवते श्री सत्यनारायणाय नमः। बेलपत्र दियो एकटा, इदं बिल्वपत्रम ओम भगवते श्री सत्यनारायणाय नमः। जल लियो, कहियो एतानि गंध पुष्प धूप दीप तांबूल तथा भाग नानाविध नैवेद्यानि ओम भगवते श्री सत्यनारायणाय नमः। पुनः जल लियो, कहियो एतानि पृथुप्राणानि ओम भगवते श्री सत्यनारायणाय नमः। पुनः जल लियो, कहियो इदं ससीत दधे चिट्टान्नम ओम भगवते श्री सत्यनारायणाय नमः। जल लियो, इदम आचमनीय ओम भगवते श्री सत्यनारायणाय नमः। फूल लियो, कहियो ओम अमोघं पुंडरीकाक्षं नृसिंहं दैत्य सूदनं हृषिकेशं जगन्नाथं वागीशं वरदायकं गुणत्रयं गुणातीतं गोविन्दं गरुड़ध्वजं जनार्दनं जनानन्दं जानकी वल्लभं जयम प्रणमामि सदा सत्य नारायण मतः परम दुर्गमे विषमे भूरे शत्रुभिः परिपीडिते विविधापत्सु दुष्टेषु तथान्ये स्वपि यद भयं नामान्ये तानि संकृत्य ईप्सितं फलमाप्नुयात् सत्यनारायणं देवं वन्देहं कामदं प्रभुं लीलया च ततं विश्वं येन तस्मै नमो नमः। एष पुष्पाञ्जलि ॐ भगवते श्री सत्यनारायणाय नमः। अक्षत लिय, कहियो ओम भूर्भुवस्वः श्री हनुमान। इहा गच्छ इह तिष्ठ। चल लिया एतानि पाद्यादीनि एषोलका ओम श्री हनुमते नमः। चनल लिअ फूल में लगा के कहियो इदम अनुलेपनम ओम श्री हनुमते नमः। फूल में सिंदूर लगा के लिअ कहियो इदम सिंदूराभरणम ओम श्री हनुमते नमः। अक्षत लिअ इदम अक्षतम ओम श्री हनुमते नमः। फूल लिअ ललका वाला इदम पुष्पम ओम श्री हनुमते नमः। बिलपत्र एकटा इदम बिल्वपत्रम ओम श्री हनुमते नमः। दुइब एकटा इदम दुर्वादलम ओम श्री हनुमते नमः। जल लिअ एतानि गंध पुष्प धूप दीप तांबूल तथा भाग नानाविध नैवेद्यानि ओम श्री हनुमते नमः। पुनः जल लिअ इदम आचमनीयम ओम श्री हनुमते नमः। फूल लिअ ललका। ओम अतुलित बल धाम हेम शैलाभ्य देहा तनुज बल कृशानो ज्ञानिनाम अग्रगण्य सकल गुण निधान वानराणामधीशः रघुपति प्रिय भक्त वात जात नमामि। ये सब पुष्पांजलि ओम श्री हनुमते नमः। ओम हाराय नमः ओम महेश्वराय नमः ओम शूलपाणे नमः ओम श्री शूलपाणे इह सुप्रतिष्ठितो भव। अक्षत लए कऽ दोनों हाथ से विश्वे देवा सह्य मादयन्ताम् ओम प्रतिष्ठागक ओम भूर्भुवः श्री गौरी शंकरौ इहा गच्छताम् इह तिष्ठताम्। जल एतानि हाथ जल पाद्यादीनि हे स्वर्गः ओम श्री गौरी शंकराभ्यां नमः। चानन्द्यो इदमनुलेपनम् ओम श्री गौरी शंकराभ्यां नमः। अक्षत अक्षत लिय इदम अक्षतम ओम श्री गौरी शंकराभ्यां नमः। फूल लिय इदम पुष्पम ओम श्री गौरी शंकराभ्यां नमः। बिलपत्र लिय एकटा इदम बिल्वपत्रम ओम श्री गौरी शंकराभ्यां नमः। दू तीनटा दुइब लिय इदम एतानि दुर्वादलानि ओम श्री गौरी शंकराभ्यां नमः। जल्य एतानि गंध पुष्प धूप दीप तांबूल तथा भाग नानाविध नैवेद्यानि ओम श्री गौरी शंकराभ्यां नमः। पुनः जल्य इदम आचमनीयम ओम श्री गौरी शंकराभ्यां नमः। फूल्य ओम शानन्दमानन्दवने वसन्त आनन्द कन्द महत पाप वृत्त वाराणसीनाथ मनाथनाथं श्री विश्वनाथं शरणं प्रपद्ये। मन्दारमालाङ्कुलितालकाये कपालिमालाङ्कितशेखराय। दिव्यांबराय चदगंबराय नमः शिवाय च नमः शिवाय। ओम सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जैन्यां महाकालमङ्गारममलेश्वरं परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करं सेतुबन्धे तु रामेशं नागेशं दारुकावने वाराणस्यां तु विश्वेशं त्र्यम्बकं गोतमीतटे हिमालये तु केदारं भूष्मेशं च शिवालये। एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन् नरः सप्त जन्म कृतं पापं स्मरणेन विनश्यते। कयो ये सब पुष्पाञ्जलि। ओम श्री गौरी शंकराभ्यां नमः। एकटा फूल में चानन लगाबू, अक्षत लिअ, जल लिअ। एतानि सजल गंधाक्षत पुष्पाणि ओम ब्रह्मणे नमः। केराक पात ओकरा हाँ, छै। एकटा प्रसाद देथिन। एकटा प्रसाद। पता पर लागल हेतै। दही चूड़ा एकटा प्रसाद। तत्र have Ganga Yamuna च वेणी गोदावरी सिन्धु सरस्वती च सर्वाणि तीर्थानि वसन्ति तत्र यत्राच्युतोदार कथा प्रसङ्गः। ॐ नारायणं नमस्कृत्य नरं चैव नरोत्तमः देवीं सरस्वतीं चैव ततो जयमुदीरयेत्। एकदा मुनयः सर्वे सर्वलोकहिते रताः सुरम्ये नैमिषारण्ये गोष्ठीं चक्रुर्मनोरमाम्। तत्रान्तरे महातेजा व्यासशिष्यो महायशा सूतशिष्यगणैर्युक्तः समायातो हरिं स्मरन् तमायान्तं समालोक्य सूतं शास्त्रार्थपारगं नेमुः सर्वे समुत्थाय शौनकाद्यास्तपोधना। सोऽपि तान् सहसा भक्त्या मुनिना परम वैष्णवान् ननाम दण्डवद्भूमौ सर्वधर्मविदां वरा वरासने महाबुद्धिस्तैर्दत्ते मुनिसत्तमः। उवाच सदसो मध्ये सर्वे शिष्यगणैर्वृतः। तत्रोपविष्टं तं सूतं शौनको मुनिसत्तमः बद्धाञ्जलिरिमां वाचं वाच विनयान्वितः। शौनकोवाच महर्षे सूत सर्वज्ञ कलिकाले समागते केनोपायेन भगवान् हरिभक्तिर्भवेन्नृणां कलौ सर्वे भविष्यन्ति पापकर्म परायणा वेद विद्या विहीनास्त तेषां श्रेयः कथं भवेत्। कलावनगत प्राणा लोका स्वल्पाय कस्तदा निर्धनाः भविष्यन्ति नानापीडापीडिता प्रयासाद्यं सुकृतं शास्त्रेषु श्रूयते द्विजा। तस्मात् केऽपि करिष्यन्ति कलौ न सुकृतं जना सुकृतेषु विनष्टेषु प्रवृत्ते पापकर्मणि सवंसा प्रदयं सर्वे गमिष्यन्ति दुराशया स्वल्पश्रमैरल्पवित्तैरल्पकाले सत्तम। यथा भयेन महापुण्यं तथा कथय सूतना यस्योपदिशतः पुण्यं पापं वा कुरुते जनः स्वतद्भागे भवेन्मर्त्या इति शास्त्रेषु निश्चितं पुण्योपदेशतया केतवश्च विवर्जितः पापायन विरोधे च तत्वारकेषु भो महाज्ञानं सम्प्राप्य संसारे या परेभ्यो न यच्छते ज्ञानरूपी हरिस्तस्मै प्रसन्न इव नेप्स्यते। ज्ञानरत्नैश्च परसन्तोष किन्नरः स्वज्ञेयः सुमते नूनं नररूपधरो हरे वृत्तिन तपसा किं वा प्राप्स्यते वाञ्छितं फलं तत्सर्वं श्रोतुमिच्छामि कथयस्व महामते। तो हे मुनिशार्दूल वेद वेदांग पारगः त्वधृतेन हि वक्तान्यो यतस्त्वं व्यासशासितः। सुतुवाच धन्योऽसि त्वं मुनिश्रेष्ठः त्वमेव वैष्णवाग्रणि यतस्तमस्तभूतानां हितं वाञ्छसि सर्वदा। शृणु शौनक वक्ष्यामि। यतव्याश्रोतुमिष्यते नारदेनेव मुक्तासन भगवान् कमलापदेशोर्षे जथेवाह दक्षिणोध्वं समाहिता एकदा नारदो योगी नरानुग्रह काञ्च्या वैष्णव विविधान् लोकान् मर्त्यलोकमुपागतः तद्दृष्ट्वा जनाः सर्वे नानादुःखसन्विता नानायोनिसमुत्पन्ना क्लिश्यन्ते पापकर्मभिः केन उपायेन चेतेषां दुःखनाशो भवेद्रोमिति सञ्चिन्त्य मनसा विष्णुलोकं गतः सदा तद् नारायणं देवं शुक्लवर्णं चतुर्भुजं शङ्खचक्रधरं देवं वनमाला विभूषितं दृष्ट्वा तं देवदेवेशं स्तोतुं समुपचक्रमे नारदवाच नमस्ते वाङ्गनोतीता रूपायानन्द शक्ते आदिमध्यान्तहीनाय निर्गुणाय गुणात्मने सर्वेषामादिभूताय भक्तानां मार्तिनाशने श्रुत्वा श्रुतं ततो विष्णुर्नारदं प्रत्यभास श्रीभगवानुवाच किमर्थमागतोऽसि त्वं किं ते मनसि वर्तते कथयस्व महाभाग तत्सर्वं कथयामि ते। नारदवाच मर्त्यलोके जनाः सर्वे नानाक्लेशसमन्विता नानायोनिसमुत्पन्ना पच्यन्ते पापकर्मभिः तत् कथं समये नाथ लघुपायेन तद्वद श्रोतुमिच्छामि तत्सर्वं कृपास्ति यदि ते मयि। श्रीभगवानुवाच साधु पृष्ठं त्वया वत्स लोकानुग्रह कामया यत् कृत्वा मुच्यते मोहात् तच्छृणोत्व वदामि ते। व्रतमस्ति महापुण्यं स्वर्गे भुवि च दुर्लभं तव स्नेहान् मया विप्र प्रकाशे क्रियते धुना सत्यनारायणस्येदं व्रतं सम्यक् विधानतः कृत्वा सद्यः सुखं भुक्त्वा परत्र मोक्षमालभेत। तच्छ्रुत्वा भगवद्वाक्यं नारदः पुनरब्रवीत्। नारदवाच किं फलं किं विधानं च कृतं केन व्रतोत्वं तत्सर्वं विस्तराद् ब्रूहि कदा कार्यं हि तद्व्रतं। श्रीभगवानुवाच दुःखशोकादिशमनं धनधान्यप्रवर्धनं सौभाग्यसन्ततिकरं सर्वत्र विजयप्रदं यस्मिन् कस्मिन् दिने मर्त्यौ भक्तिश्रद्धासनमिता सत्यनारायणं देवं ये तुष्टो निशामुखे ब्राह्मणर्बान्धवश्चैव सहितो धर्मतत्परः नैवेद्यं भक्तितो दद्यासवादं भक्तमुत्तमं भाफलं धृतं क्षीरं गोधूमश्च चूर्णकम् अभाविसार्लिचूर्णं वा शर्करा च गुन्धं ददा सपादं सर्वभक्ष्याणि एकीकृत्य नैवेद्ये विप्राय दक्षिणां दद्या कथं श्रुत्वा जनैः सह ततश्च बन्धुभिः सार्धं विप्रेभ्यः प्रतिपादन् प्रसादं भक्त्येत् भक्त्या निर्जगीदातिकां चरेत् ततस्तु स्वगृहं गच्छेत् सत्यनारायणं स्मरन्। एवं कृते मनुष्याणां वाञ्छासि ध्रुवं विशेषता कलियुगे नान्योपायस्य भूतले कथं समय प्रवक्ष्यामि कृतं येन पुरादज कश्चित् काशीपुरीवासी विप्र आसीत् स निर्धना सुधा कृष्णा कुलो भूत्वा सततं भ्रमते महिं दुःखितं ब्राह्मणं दृष्ट्वा भगवान् ब्राह्मण प्रिया बृहवामन रूपा सन् प्रपच्छद मातरा किमर्थं भवसे विप्रां महिं कृष्णां सुदुःखिता तत्सर्वं श्रोतुमिच्छामि कथ्यतां इति रोचते विप्रवाच ब्राह्मणोति दरिद्रोऽहं भिक्षार्थं भ्रमते महिम् उपायं इति जानासि कृपया कथय प्रभो। बृहवामनुवाच सत्यनारायणो विष्णुर्वाञ्छितार्थः फलप्रदः तस्य संयुत शार्दूल कुरुस्वव्रतमुत्तमं यत्कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः। विधानस्य व्रतस्यास्य विप्राय भाससङ्गतं सत्यनारायणो देवस्तत्रैवान्तर्धीयत ततः प्रातः करिष्यामि व्रतं मनसि चिन्तितमिति सञ्चिन्त्य विप्रोऽसौ रात्रौ निर्दाङ् न चालभत्। ततः प्रातः समुत्थाय सत्यनारायण व्रतं करिष्यहं च सङ्कल्प्य भिक्षार्थमगमद्विजा तस्मिन्नेव दिने विप्रापुरं द्रव्यवास्तवान् तेनैव बन्धुभिः सार्धं सत्यस्य व्रतमाचर सर्वदुःखविनिर्मुक्ता सर्वसम्पत्समन्विता बभूव दुरश्रेष्ठो व्रतस्या सर्वभावतः। तथा प्रभृति कालं च मासि मासि व्रतं कृतं श्रुत्वाच एवं नारायणाद्येवात् व्रतं ज्ञात्वा दिवोत्तमं सर्वपापिनिर्मुक्तो दुर्लभं मोक्षमाप्नुयात्। व्रतं चेदददा विप्रा पृथिवीं सन्तरिष्यते तदेव सर्वदुःखं हि नराणां च विनश्यति। एवं नारायणेनोक्तं नारदाय महात्मने ममापि कथितं विप्रा किमन्यत् कथयामि ते। शुनकवाच तस्माद् विव्रतं केन पृथिवीं चरितं मुने तत्सर्वं श्रोतुमिच्छामि श्रद्धास्माकं व्रजायते। श्रुत्वाच शृणुध्वं मुनयः सर्वे तस्मादेन कृतं भुवे। एकदा स्वद्विजवरो यथा विस्तरे बन्धुभिः स्वजने सार्धं व्रतं कर्तुं समुद्यतः। एतस्मिन्नन्तरे काले काष्ठकेतुः समागतः बहिष्काष्ठं संस्थाप्य विप्रस्य मन्दिरं यो तृष्णाया पीडितात्मा स विप्रं दृष्ट्वा यथाभिधं प्राणिपत्य द्वयं प्राह किमिदं कृते त्वया कृते किं फलमाप्नोति विस्तरादवद मे प्रभो। विप्रवाच सत्यनारायणस्येदं व्रतं सर्वेप्सितप्रदं। दुःख शोकादिशमनं सर्वत्र विजयप्रदं धन धान्य सततिकरं सर्वेषां सुतप्रदं यस्वप्रसादान मे सर्वं धन धान्यादिकं महदतस्तु तद्व्रतं ज्ञात्वा काश्यकर्तातिहर्षितः उपोजलं प्रसादं च भूत्वा तन्नकरं यो सत्यनारायणं देवं चिन्तयस्थिरमानसः काष्ठं विक्रियाय नगरे प्राप्स्यते चादयद्धनं तेनैव सत्यदेवस्य व्रतं सम्यक् करोम्यहमिति सञ्चिन्त्य मनसा काष्ठं कृत्वा तु मत्स्यके जगामो नगरे रम्ये धनीनां यत्र संस्थितिः तद्दिने काष्ठमूल्यं च द्विगुणं प्राप्तवान् सो ततः प्रसन्नहृदयः सुपक्वं कदलीफलं शर्करा घृतदुग्धं च गोधूमश्च चूर्णकं प्रतीकं तु सपादं च गृहीत्वा स्वगृहं यो ततो बन्धुं समाहूय चकार विधिवद्व्रतं तद्व्रतस्य प्रभावेन धनपुत्रान्वितो भवत् इह लोके स्वं भुक्त्वा चान्ते सत्यपुरं यो पुनरन्यत् प्रवक्ष्यामि। शृणुध्वं मुनिसत्तमः आसीदुल्का मुखो नाम नृप्तिर्बलिनां जितेन्द्रिय सत्यवादी यो देवालयं प्रति दिने दिने धनं दत्त्वा द्विजान् सन्तोषयन् सुधि भार्या तस्य प्रमुदा च सरोजवदना सती सत्यव्रतं भद्रशीला सिन्धुतीरे करुणमुने तस्मिन्नन्तरे तत्र साधुरेका समागता वाणिज्यार्थं बहुधनैरत्नादे परिपूरितं नावं तीरे जगामो तत्र कृते दृष्ट्वा तद्गतं सम्यक् प्रवचविन्यान्वितः साधुर्वाच किमिदं कुरुषे राजन् भक्तियुक्तेन चेतसा प्रकाशं कुरु तत्सर्वं श्रोतुमिच्छामि साम्प्रतं। राजोवाच पूजनं क्रेति साधौ विष्णोरतुलते सावृतं च स्वजनैः सार्धं पुत्रादि प्रावृतय मया मृत्युवाच ततो नत्वा राजानं मधुरं वचः सङ्गं कथयमे राजन् व्रतमेतत् करोम्यहमपि सन्ततिः नास्ति सत्यमेतद् ब्रवीम्यः। ततो विधानतो राजा कथयामास तद्व्रतं राज्ञो मुखात् व्रतं श्रुत्वा परं हर्षमुवाचवान्। ततो निवर्त्य वाणिजा सानन्दो गृहम् आगता भार्यायै कथितं सर्वं व्रतं च सन्तते प्रदं तथा व्रतं करिष्यामि यदा मे सन्ततिर्भवेत् कस्मिंश्चित् दिवसे तस्य भार्या लीलावती सती गर्भयुक्ता नन्दचित्ता भद्धर्मपरायणा पूर्णे गर्भे तु जाता बालिका चाते निर्मला दिने दिने वर्धमाना शुक्लपक्षे च धाससे ततो वनिष्ठायाश्च जातकर्मादिकं चरन् नाम्ना कलावती चेति तन्नाम कर्णं कृतं ततो लीलावती प्राह स्वामिनं मधुरं वचा न करोषि किमर्थं वा पुरा यच प्रसुतं विवाह समीप्यस्या करिष्यामि व्रतं प्रिये इति भार्या समाश्वास्य जगाम नगरं प्रति। ततः कलावती कन्या वर्धिता पितृवैश्वने दृष्टः कन्यां ततः साधुर्नगरे बन्धुभिः सह मन्त्रित्वा दूतं दूतं प्रेषयामास धर्मेत् विवाहार्थं च कन्याया वरं शेषं विचार्यन्तेनाज्ञप्तस्य दूतोऽसौ काञ्चनं नगरं यो तस्मादेकं वणिक्पुत्रं समादाय गतो हि स दृष्ट्वा तु सुन्दरं बालं वणिक्पुत्रं गुणान्वितं ज्ञातिभिर्बन्धुभिः सार्धं परितुष्ट्येन चेतसा दत्तवान् साधुपुत्राय कन्यां विधिविधानता। ततो भाग्यवशातेन विस्मृतं व्रतमुत्तमं विवाह समीप्यस्य तेन रुष्टभवद्विभो ततः कालेन कियता निजकर्म विशारदा वाणिज्यार्थं गतः शीघ्रं जामात्रा सहितो वणिक् रत्नसमर्पणे रम्ये गत्वा सिन्धुसमीपता वाणिज्यं कुरुते साधुर् जामात्रा श्रीमता सह पुरनिर्माय नगरे चन्द्रकेतुर्निपस्य च। एतस्मिन्नेव काले तु सत्यनारायण प्रभु भीष्टप्रतिज्ञमालोक्य शापं तस्मै प्रदत्तवान् स्वप्रभृतियत्कालं महद्दुःखं भविष्यति। तस्मिन्नेव दिने राज्ञो धनमादाय तस्करः तेनैव वर्तमाना यातः पृष्ठदेशं विलोकयन् तेन दूतान् समाहूय निजमाज्ञं च दत्तवान्। तत्पश्चात् आवकान् दूतान् दृष्ट्वा भीतेन चेतसा धनं संस्थाप्य तत्रैव गतः शीघ्रमलक्षितः। ततो दूताः समायाता यत्रास्ते सज्जनो वणिक् दृष्ट्वा निबधनं तत्र बद्ध्वा दूता वणिक्सुतो हर्षयुक्ता धावमाना ऊचुर्निव समीपतः तत्क्रोधो समानीतो विलोक्याज्ञापय प्रभो तेनाज्ञप्त तथा दृढं बद्ध्वा तु सा पित्र्यो महादुर्गे करागारे विचार्यन् माय्यासतदेवस्य न श्रुतं च तयोर्वचः। ततस्योर्धरं राज्ञा गृहीतं चन्द्रकेतुना तच्चापा च तयोर्गेहे भार्या च दुःखिता चोरेण अपहृतं सर्वं गृहे यच्च स्तं धनम् आधिवादि समायुक्ता क्षुद्पिपासात् पीडिता अन्न चिंता परा भूत्वा भ्रमते च गृहे गृहे सा कलावती कन्या भ्रमते प्रतिवासरम्। एकस्मिन् दिवसे रात्रौ क्षुधारता मन्दिरं गत्वा वस्तव्रतं तत्र सत्यनारायणस्य च। उपविश्य कथं श्रुत्वा वरं सम्प्रार्थ्य वाञ्छितं प्रसादं भक्षणं कृत्वा यो रात्रो गृहं वर्धिततो लीलावती कन्या भर्तयामास तां भृतं पुत्री रात्रो तां कुत्र किं ते मनुष्य वर्तते द्विजाले व्रतं माता दृष्टं वाञ्छितं तच्छ्रुत्वा कनका वाक्यं व्रतं कर्तुं समुद्यता स्वसुदासावनिं भार्या सत्यनारायणस्य च व्रतं हि कुरुते साध्वे बान्धवे स्वजने सह भर्तृ जामातरो क्षिप्रां मा गच्छेतां इति देवं वरं याचे सत्यदेवं पुनः पुनः अपराधं च भर्तु मे जामातुः छन्तु मर्हसि वृत्तिर्तेन तुष्टोऽसौ सत्यनारायण प्रभो दर्शयामासु स्वप्नैः चन्द्रकेतु नृपोत्तमं बन्धनानमुच्य प्रातर् वणिजो नृपसत्तमं धियं धनं तत्सर्वं विजययुक्तं हृतं चेत् नो चेत् वाङ्नाशयिष्यामि स राज्याधनपोत्रकम् एवमाभास राजानं धानगम्यो भवत्प्रभो तथा प्रभात समये राजा च स्वजने सह उपविश्य समाबध्य प्राह पूर्जनपति बद्धो महाजनौ शीघ्रं मोचयध्वं वनिसुतौ इति राज्ञो वद श्रुत्वा मोचे त्वा महाजनो समान्य निप्रसागरे प्रोचुस्ते विनयान्विता अनितो दो वनिपुत्रो मुक्तो निकटबन्धनात् तो महाजनो नत्वा चन्द्रकेतु निपोत्तमम् सुरन्तौ वरवृत्तान्तं विस्मयाद् भयविभवलो राजा वनिसुतावीक्ष्य प्रवाच सादरं वचः देवाप्राप्तं महादुःखम् इदानीं नास्ति भयमिदानीं कर्तुमुचितं घोरकर्मादिकं च ततो निवगीयः सर्वं नित्यकृत्यं समाभज शुक्लाम्बरधरो शीघ्रं समामध्ये समागतो ततो निवरः श्रीमान् स्वर्णरत्नभूषणे पुरस्कृत्य वणिपुत्र वचसा प्रेरणयन् मृतं पुराणितं च यद्द्रव्यं द्विगुणीकृत दत्तवान् प्रोवाच तो ततो राजा गच्छ साधो निराश्रम राजानं प्राणिपत्याः गन्तव्यं तत्प्रसादतः श्रुतवाच यात्रां कृत्वा तः साधुर् मंगलाचारपुरधिकां ब्रह्मणाय धनं दत्त्वा सहर्षं योग्य दूरे गते साधो सत्यनारायण प्रभु जिज्ञासां कृतवान् साधो किमस्ति तदनो तव ततो महाजनो मत्तो हेनया च बृहस च कथं पृष्ठे भूदण्डे मुद्रां किं लघुमिच्छसे लतापत्रादिकं चैव वर्धते तन्नो निःश्रं च वच श्रुत्वा सत्यं भवतु तद्वचः एवमुक्त्वा गतः शीघ्रं दण्डितस्य सैभतः गते दण्डिनि साधुश्च कृत्य नित्यग्रे सदा उदितान्तरणे दृष्ट्वा विस्मयं परमं यो लतापत्रादिकं दृष्ट्वा मूर्छितो न्यपतद् भुवि लब्धसंज्ञो वणिक्पुत्रः ततश्चिन्तान्वितो जामातः तुष्टो कान्तो वचनं चेदमब्रवीत् किमर्थं पुरुषे शोकं सापोदस्तस्य दण्डिना शक्यते तेन सर्वं हि कर्तुं हर्तुं न संशयः अतस्तच्छरणं याहि वाञ्छितार्थो भविष्यति जामातुश्च वद श्रुत्वा ततस्कासङ्गतः दृष्ट्वा तो दण्डिनां भक्त्या नत्वा प्रोवाच साधनं मया दुरात्मा देवा मुग्धेन तं माया यो दुःखं तद्वचो नाथ दोषं मे क्षन्तुमर्हसि यतः परितः सर्वे क्षमा सारा हि साधवः पुनः पुनः सतो नत्वा रोदशोकविमला त्वं वाचतो दोदण्डे विलपन्तं विलोक्य च मारधे शृणु मे वाक्यं मम पूजा बहिर्मुखं मम वाक्याय दुर्बुद्धे लब्धं दुःखं मोर्मुहुः तच्छ्रुत्वा भगवद्वाक्यं श्रुतिं कर्तुं समुद्यता साधुर्वाचा त्वं माया मोहिता सर्वे ब्रह्मत्याश्रितलोकसा न जानन्ति गुणं रूपं तवाश्चर्यमिदं मूढोऽहं प्राकथं जाने मोहितस्तव माया प्रसीद पूजयिष्यामि यथा विभविस्तरे पुत्रं वृतं च समृद्धिं पाहि मां शरणागतं श्रुत्वा सवाधिकं वाक्यं परितुष्टो जनार्दना वरं च वाञ्छितं दत्त्वा तत्रैवान्तर्धीयत ततोऽसौ नावमारुह्य दृष्ट्वा रत्नादिपूरितां कृपया सतदेवस्य सफलं वाञ्छितं मम इत्युक्त्वा स्वजने सार्धं पूजां कृत्वा यथाविधि हर्षेण महता साधु प्रियाणां च करोददानवा नावं संवाय वेगेन स्वदेशमगमतता ततो जामातरं प्राह वत्स वत्स पुरी मम दूतं च प्रेषयामास निजवृत्तस्य रक्षकां ततोऽसौ नगरं गत्वा साधुर्भार्यां विलोक्य च प्रोवाच वाञ्छितं वाक्यं दत्त्वा बद्धाञ्जलिशना तटे तु नगरस्यैव जामात्रा सहितो वणिक् आगतो वंशवर्गैः। धनैर्बहुभिः सदा श्रुत्वा दूतस्य तद्वाक्या महाहर्षयुक्ता सती सत्यपूजां ततः कृत्वा प्रवाच तमजां हृदे भजामि शीघ्रमागच्छ साधु सन्दर्शनाय च इति मात्रे वचः श्रुत्वा व्रतं कृत्वा समाप्य च प्रसादं च परित्यज्य गतः सापि प्रतिं प्रति तेन रुष्ट सत्यदेवो भर्तारं दर्दिं भता संहृत्य च धने सार्धं जले तस्मिन् यमज्यत ततः कलापति कन्या नावलोक्य निजं प्रति शोकेन महता ततो दन्ति चावदत् बहुविधता दृष्ट्वा तदा विधां कन्यां न दृष्ट्वा तत्पतिं दले भीतेन महता साधु किमाश्चर्यं इदं दुते चिन्तयामास तस्य सर्वे बहु ततो लीलावती साध्वी दृष्ट्वा च विह्वलासिते विरलापाति दुःखेन भर्तारं चेदमप्रवेदानि लोकया सार्धं मदृश्यो भूतलक्षिता न जाने केन देवेन हेलया चापहारिता सत्यदेवस्य माहात्म्यं किं वा ज्ञातुं न शक्यते इत्युक्त्वा विलापात तत्रत्ये स्वजने सह ततो लीलावती कन्या क्रोधे कृत्वा रुरोध च ततः कलावती कन्या नष्टे स्वामिन दुःखिता गृहीत्वा मधुकं तस्य अनुगन्तु मनोधे कन्याया सरितं दृष्ट्वा स भार्यः स जनो वने अतिशोकेन सन्तप्तस्य दयामास धर्मे धृतो हि सत्यदेवेन जामाता सत्यं माया सत्यपूजां करिष्यामि यथा विभविस्तरे इति सर्वान् समाहूय कथ्यश्च मनोरथं नत्वा च दण्डवद्भूमो सत्यदेवं पुनः पुनः ततस्तु च सत्यदेवो गगनाद वनिजं प्रति जगादवचनं चेदं निर्भिद्यं च मन्ये च आगता स्वामिनं दृष्टो अतो दृश्यो भवत्पदे गृहं गत्वा प्रसादं च भूत्वा चायाति चेत् पुनः लब्धभर्तिष्ठा साधो भविष्यति न संशयः। ततः प्राणदं वाक्यं श्रुत्वा गगनमण्डले क्षिप्रं तदा गृहं गत्वा प्रसादं प्रतिगृह्य च अपत्स पुनरागत्य पतिं नाभिजने सह ततः कलावती तुष्टा जगाद पितरं प्रति एहि तात गृहं यामो विलम्बं गुरुसे गतं तच्छ्रुत्वा कनका वाक्यं व्रतं तच्छ्रुत्वा कनका वाक्यं सन्तुष्टो भून्मणिसुता भोजनं सत्यदेवस्य कृत्वा बहुविधानतः धनिर्वं भोजने सार्धं जगामो निजमन्दिरं मासि मासि सङ्क्रान्त्यां पूजां कृत्वा यथाविधि इह लोके स्वां भुक्त्वा चान्ते सत्यफलं एव। अथ चान्यत् प्रवक्ष्यामि शृणुध्वं निसत्तमः। आसीत् वंशध्वजो राजा प्रजापालन तत्परः प्रसादं सत्यदेवस्य त्यक्त्वा दुःखमाप्त सः एकदा स वनं गत्वा हत्वा बहुविधान् मृगान् आगत्य वटमूले च दृष्ट्वा सत्यस्य पूजनं गोपाः कुर्वन्ति सन्तुष्टा नित्यगीतपरायणाः। राजा दृष्ट्वा तु दर्पेण नागतो ननाम स ततो गोपगणाः सर्वे प्रसादं सन्निधौ संस्थाप्य पुनरागत्य भूत्वा सर्वे यथेप्सितं प्रसादं परित्यज्य राजा दुःखमाप्तवान् तस्य पुत्रसुतं नष्टं धन धान्यादिकं च सत्यदेवेन तत्सर्वं नाशितं मम निश्चितम्। अतस्तत्रैव गच्छामि यत्र देवस्य पूजनं मनसेते विदिश्य यो गोपालसन्निधिं ततोऽसौ सत्यदेवस्य पूजां गोपगणैः सह भक्तिश्रद्धान्वितो भूत्वा चकार विधिना नृप तद्व्रतस्य प्रभावेन धनपुत्रान्वितो भवति इह लोके सुखं भूत्वा पश्चात् सत्यगुणं ययो य इदं कुरुते सत्यव्रतं परं दुर्लभं शृणोति च कथां पुण्यां भक्तियुक्तेन चेतसा धन धान्यादिकं तस्य भवेत् सत्यप्रसादः। दरिद्रो लभते वित्तं बद्धो मुच्येत बन्धनात् भीतो भयात् प्रमुच्येत सत्यमेव न संशयः। ईप्सितं च फलं भूत्वा चान्ते सत्यपुरं व्रजेत् इति वः कथितं विप्रा सत्यनारायणं व्रतं यत्कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः। विशेषतः कलियुगे सत्यपूजा फलप्रदा केचित् कालं भविष्यन्ते सत्यमेषां तमेव हि सत्यनारायणं केचित् सत्यदेवं तथा भवे नानारूपधरो भूत्वा सर्वेषां ईप्सितप्रदः भविष्यते कलो विष्णु सत्यरूपी सनातन। य इदं पठते नित्यं शृणोति मुनिसत्तमः तस्य नश्यन्ति पापानि सत्यदेव प्रसादतः तस्य नश्यन्ति पापानि। सत्यदेव प्रसादतः श्री स्कंद पुराणे रेवाखंडे श्री सत्यनारायण व्रत कथा सप्तमोऽध्यायः। ચાલુ કર દે. माइक लगा छियै से नहि एबै तहन लगाबै पड़त। માઇક લગાવી દો. माइक लागल छै। દરવી ને.